नमो नमः मित्राणि, अहं बेलूरतः प्राणानन्दः। स्वकीयान् विचारान् ज्ञानयोगोपरि कथयामि। अत्र अनेके यज्ञाः सन्ति, अनेकेषु यज्ञेषु ज्ञानयज्ञः श्रेष्ठः इति मन्यते इति श्रीमता योगेश्वरेण श्रीकृष्णेन कथितमस्ति। श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परं तपः, सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। ज्ञानम् एव श्रेष्ठमस्ति, ज्ञाने सर्वेषामेव परिसमाप्तिर्भवति। श्रेयान् द्रव्यमयात् द्रव्ययज्ञात् अस्माभिः द्रव्याणि प्रदीयन्ते याचकेभ्यः, गुरुभ्यः, ज्येष्ठेभ्यः, श्रेष्ठेभ्यः, परम् एतादृशेभ्यः द्रव्ययज्ञेभ्यः अपि ज्ञानयज्ञः श्रेष्ठः अस्ति। ज्ञानस्य वितरणं निष्कामरूपेण कर्मकरणं समदर्शित्वं सर्वेषु ईश्वरस्य दर्शनं निर्लिप्तत्वम् एते सर्वे एव ज्ञानयज्ञे समयन्ति। ज्ञानयज्ञः एतेषु यज्ञेषु श्रेष्ठः, द्रव्ययज्ञात् श्रेष्ठः। सर्वं कर्माखिलं पार्थ, यदा ज्ञानस्य उदयः भवति तदा सर्वाणि कर्माणि एव नष्टानि भवन्ति इति भावः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। तत्त्वदर्शिनः गुरवः ज्ञानिनः एव एतादृशं ज्ञानम् अन्येभ्यः एव प्रयच्छन्ति। एतादृशस्य ज्ञानस्य प्राप्तिः परिप्रश्नेन, पुनः पुनः प्रश्नकरणेन, शङ्कानिवारणेन, गुरोः समीपे भक्तिप्रदर्शनेन, प्रणिपातेन, गुरोः सेवया, ज्येष्ठानां श्रेष्ठानां सेवया एव प्राप्यते ज्ञानं श्रेष्ठं। ज्ञानस्य प्राप्ते न किमपि अवशिष्यते। यज्ञात्वा न पुनर्मोहं एवं यस्यसि पाण्डव, हे अर्जुन, ज्ञानवान् मोहितः न भवति, अतः ज्ञानी भव, ज्ञानस्य आहरणं कुरु। सर्वं ज्ञानप्लवेनैव वृजिनं संतरिष्यसि। ज्ञानप्लवेन एव, ज्ञानरूपी नौकया एव पापसमुद्राणां पापसमुद्रस्य तरणं भवति इति भावः। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः, सर्वं ज्ञानप्लवेनैव वृजिनं संतरिष्यसि। यदि पापिनां पापी अपि कश्चित् अस्ति, यदि तस्य ज्ञानोदयः भवति तदा स पापं पारं करोति इति भावः। यथेधांसि समिद्धोग्निर्भस्मसात् कुरुते अर्जुन, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। यथा अग्निः यथांसि एव ज्वालयति, तथा एव ज्ञानाग्निः सर्वाणि कर्माणि एव नाशयति। अतः ज्ञानं सर्वोपरि वर्तते, न हि ज्ञानेन सदृशं पवित्रं इह विद्यते, तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। अतः एतादृशस्य ज्ञानस्य पवित्रस्य ज्ञानस्य आहरणं कुरु, प्राप्तिर्कुरु इति भावः। कः ज्ञानं प्राप्नोति? तस्य उत्तरेण श्रीकृष्णेन कथितं, श्रद्धावान् लभते ज्ञानं। यस्य मनसि श्रद्धा वर्तते स एव ज्ञानस्य अधिकारी भवति। ततः परः संहितेन्द्रियः, ततः परं येन इन्द्रियाणि एव नियन्त्रितानि स एव ज्ञानं प्राप्नोति।
प्रथमं श्रद्धावान् प्राप्नोति प्रथमं श्रद्धावान् एव ज्ञानं प्राप्नोति ततः पर जितेन्द्रियः एव ज्ञानं प्राप्नोति एवं ज्ञानं लब्ध्वा परां परा शान्तिः ईश्वरपदं प्राप्यते इति भावः श्रद्धावान् लभते ज्ञानं ततः परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अर्थात् ज्ञानी शीघ्रम् एव ईश्वरत्वं प्राप्नोति इति भावः न कर्माणि निबध्नन्ति धनञ्जयः श्रीकृष्णेन कथितं यः ज्ञानी भवति तं कर्माणि न निबध्नन्ति सर्वाणि कर्माणि एव नष्टानि भवन्ति यद्यपि भवन्ति तैः कर्मभिः स कदापि लिप्तः न भवति आसक्तः न भवति तस्मात् अज्ञानसम्भूतं हृत्स्थं ज्ञानशीनात्मनः चित्त्वा एनं संशयं योगं मातितोत्तिष्ठ भारत हे भारत हे भरतर्षभ हे भरतवंशे श्रेष्ठ अर्जुनः भवान् ज्ञानवान् भव एव यतो हि ज्ञानं हृदये स्थितं सर्वं संशयम् एव निवारयति ज्ञानम् एक असिस्वरूपः वर्तते खड्गस्वरूपः वर्तते यदा मनुष्यस्य शरीरे ज्ञानोदयः भवति तदा ज्ञानरूपी खड्गेन सह हृदये स्थितं संशयम् अंधकारं एव दूरं करोति हे अर्जुन अतः ज्ञानी भव ज्ञानेन एव तव संशयस्य दूरं भविष्यति इति श्रीकृष्णेन मार्गदर्शनं कारितम् श्लोकः पुनः वदामि तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानशीनात्मनः चित्तेन संशयं योगम् आतितोत्तिष्ठ भारत श्री शंकराचार्येण कथितं ज्ञानयोगः अर्थात् ज्ञानप्रचुरः योगः यत्र ज्ञानानां विभिन्नोदाहरणानि एव प्रदत्तानि सन्ति ज्ञानयोगः न तु एव एकेन माध्यमेन प्राप्यते ज्ञानं प्राप्तुम् एव अनेकानि सोपानानि एव वर्तते तानि सर्वाणि एव अस्मिन् ज्ञानयोगे श्रीमद्भगवद्गीतायां कथितमस्ति श्लोकाः यादृशाः सरलाः न प्रतीयन्ते न तु तादृशाः सहजाः ते भावगर्भिताः बोधेन एव श्लोकाः गम्यमानाः भवन्ति अनुभवेन एव श्लोकाः गम्यमानाः भवन्ति अतः श्लोकानां सम्यक्तया पाठनम् अनुचिन्तनम् अनुशीलनं परिशीलनं समीक्षणं सर्वाणि एव अपेक्षन्ते अहं स्वल्पबुद्धिः सम्यक् एव 1% ततो न्यूनमपि प्रयासः कृतः अयं प्रयासः भवताम् एव अन्वेषणाय गवेषणाय चिन्तनाय समीक्षणाय एव एकः सूत्रवत् अस्ति नमो नमः।